श्रीमद् वाल्मीकि रामायणं अरण्यकाण्डं पञ्चत्रिंशः सर्गः निश्चित सीतापहारः सूज्वल परिच्छद परिवारितो रथारूढ उत्साही रावणो दक्षिण सागरानूपान् यतिक्रामन्नमृता हरणोद्यत सुपर्णादिष्ठानां सुभद्रनाम व्यग्रोधमम् अवलोक्य मारीचाश्रमं प्राप तेन कृतातित्यः पृष्टश्च स्वागमन हेतुं निवेदितुम् उपक्रमते ततश्रुत्पनकवाक्यं तच्छ्रुत्वा रोमहर्षणं सचिवानभ्यनुज्ञाय कार्यं बुद्ध्वा जगामः तत्कार्यमनुगम्यान्तन् अनुगम्यान्तर् यथावधुपलभ्य च दोषानां च गुणानां च सम्प्रधार्य बलाबलम् इति कर्तव्यमित्येव कृत्वा निश्चयमात्मनः स्थिरबुद्धिस्ततो रम्यां यानशालां जगामः यानशालां ततो गत्वा प्रच्छन्नं राक्षसाधिपः सूतं संचोदयामास रथ संयुज्यतामिति एवमुक्तशनैनैव सारथिर्लघु विक्रमः रथं संयोजयामास तस्याभिमतमुत्तमं कामगं रथमास्थाय काञ्चनं रत्नभूषितं पिशाचवदनैर्युक्तं खरैस्तनकभूषणैः मेघप्रतिमनादेन सतेन धनदानुजः राक्षसाधिपति श्रीमान् ययौ नदनधिपतिं सश्वेतवालव्यजन श्वेतच्छत्रोदशाननः स्निग्धवैदूर्यसङ्काशस्तप्तकाञ्चनभूषणः दशग्रीवो विंशतिभुजो दर्शनीयपरिच्छदः त्रिदशारिर्मुनिर्दग्नौ दशशीर्ष इवाद्रिटा इवाद्रिराट् कामगं रथमास्थाय शुशुभे राक्षसाधिपः विद्युन्मण्डलवान् मेघः सवालक इवाम्बरे सशैलसागरानूपं वीर्यवानवलोकयन् नानापुष्पफलैर्वृक्षैरनु अनुकीर्णन् सहस्रशः शीतमङ्गलतोयाभिः पद्मिनीभिः समन्ततः विशालाक्षै आश्रम अलङ्कृतं कदल्यटविसंशोभं नारिकेलोपशोभितं सालैस्तालैस्तमालैश्च तरुभिश्च सुपुष्पितैः अत्यन्त नियताहारै शोभितं परमर्षिभिः नागै सुपर्णैर्गन्धर्वैः किन्नरैश्च सहस्रशः जितकामैश्च सिद्धैश्च चारणैश्चोपशोभितम् आजैर्वैकानमैर्माशैर्वा वालकिल्यैर्मरीचिपैः दिव्याभरणमाल्याभिर्दिव्यरूपाभिरावृतं क्रीडारथविधिज्ञाभिर् अप्सरोभिस्सहस्रशः सेवितं देवपत्नीभिः श्रीमती विरूपामितं देवतानवसङ्गैश्च चरितं त्वमृताशिभिः प्लवाकीर्णं सारसै सम्प्रसादितं वैदूर्यप्रस्तरं स्निग्धं सान्द्रं सागरतेजसा पाण्डुराणि विशालानि दिव्यमाल्ययुतानि च तूर्यगीताभिजुष्टानि विमानानि समन्ततः तपसा जीवलाङ्कानां कामगान्यभिसम्पतन् गन्धर्वाप्सरसश्चैव ददर्श धनदानुजः निर्यासरसमूलानां चन्दनानां सहस्रशः वनानि पश्यन् सौम्यानि घ्राणातृप्तिकराणि च
अगुरुनाञ्च मुख्यानां वनान्युपवनानि च तक्कोलानाञ्च जात्यानां फलानां च सुगन्धिनां पुष्पाणि च तमालस्य गुल्मानि मरिचस्य च मुक्तानां च समूहानि शुष्यमाणानि तीरतः शैलानि प्रवरां शैव प्रवलानि च यांस्तथा काञ्चनानि च शृङ्गानि राजतानि तथैव च प्रस्रवणानि मनोज्ञानि प्रसन्नान् यद्भुतानि च धनधान्योपपन्नानि श्रीरत्नैरावृतानि च हस्त्यश्वर रथगाढानि नगराणि विलोकयन् तं समं सर्वतः स्निग्धं मृदु संस्पर्श मारुतम् अनूये अनूपे सिन्धुराजस्य ददर्श त्रिदिवोपमं तत्रापश्यत्स मेघाभं न्यग्रोधं मुनिभिर्वृतं समन्ताद्यस्य हता शाखा शतयोजनमायताः यस्य हस्ति नमादाय महाकायञ्च कच्छपं भक्षार्थं गरुडशाखा माजगाम महाबलः तस्य तां महस सहसा शाकां भारेण पतयो पत गौतमः सुपर्ण पर्ण बहुलां भबञ्जात महाबलः तत्र वैकानसा माशा बालकिल्या बालकिल्या मरीचिपाः आजा बभूवुर् धूम्राश सङ्गताः परमर्षयः तेषां दयातं गरुडस्तां शाकां शतयोजनां भग्नामादाय वेगेन तौ चोभौ गज कच्छपौ एकपादेन धर्मात्मा भक्षयित्वा तदामिपं विषाद विषयं हत्वा शाकया पत गौतमः प्रहर्षमतुलं लेभे मोक्षयित्वा महामुनीन् सतुतेन प्रहर्षेण द्विगुणीकृत विक्रमः अमृतानयनार्थं त्वयि चकार मतिमान् मतिम् अयोजालानि निर्मत्य भित्त्वा रत्नगृहं वरं महेन्द्रभवनाद् गुप्तम् आजगाहार आजहारामृतं ततः तं तमहर्षिगणैर्दृष्टं सुपर्णकृतलक्षणं नाम्ना सुभद्रं न्यग्रोधम् न्यग्रोधं ददर्श धनदानुजः तं तु गत्वा परं पारं समुद्रस्य नदीपतेः ददर्शाश्रममेकान्ते पुण्ये रम्ये वनान्तरे तत्र कृष्णाजिनद्धरं जटामण्डलधारिणं ददर्श निपताहारं मारीचं नाम राक्षसं सर्रावनसमागम्य विधिवत्तेन रक्षसा मारीचानार्चिता राजा सर्वकामैरमानुषैः स्वयं पूजयित्वा च भोजनेनोदकेन च अर्थोपहितया वाचा मारीचो वाक्यमब्रवीत् कच्चित्ते कुशलं राजन् लङ्कायां राक्षसेश्वर केनार्थेन पुनस्त्वं वै तूर्णमेव इहागतः एवमुक्तो महातेजा मारीचेन स रावणः ततः पश्चादितं वाक्यम् अब्रवीत् वाक्यकोविदः इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे पञ्चत्रिंशः सर्गः।